श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ तृतीयोऽध्यायः। सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलम् आदौ लोकशिश्रिक्षया यस्यां भसिशयानस्य योगनिद्रां वितन्वतः नाभिहृदाम्बुजादासीद् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वम् ऊर्जितम् पश्यन्त्यदो रूपमदभ्रचक्षुषा सहस्रपादोर्भुजाननाद्भुतं सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यं वरकुण्डलोल्लसत् एतन्नानावताराणां निधानं बीजमव्ययं यस्यां सांसेन सृज्यन्ते देवतिर्यङ्नरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मा ब्रह्मचर्यम् अखण्डितं द्वितीयं तु भवायास्य रसातलगतां महीम् उद्धरिष्यन् उपादत्त यज्ञेशः शौकरं वपुः तृतीयं ऋषिसर्गं च देवर्षित्वमुपेत्य सः तन्त्रं सात्वतमाचष्ट नैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकला सर्गे नरनारायणौ ऋषि भूत्वात्मोपसमोपेतम् अकरोद्दुस्तरं तपः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतं प्रोवाचासुरये साङ्ख्यं तत्त्वग्रामविनिर्णयं षष्ठे अत्रेः अपत्यत्वं वृतः प्राप्तो नसूयया आन्वीक्षिकीमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकूत्यां रुचेर्यज्ञोऽभ्यजायत सयामाद्यैः सुरगणैः अपात् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यां तु नाभेर्जात उरुक्रमः दर्शयन् वर्त्मधीराणां सर्वाश्रमनमस्कृतं ऋषिभिर्याचितो भेजेन्नवमं पार्थिवं वपुः दुग्धे माम् ओषधीर्विप्राः तेनायं स उसत्तमः रूपं स जगृहे मात्स्यं चाक्षुषो दधि संप्लवे नाव्यारोप्य महीमय्याम् अपाद्वैवस्वतं मनुं सुरासुराणाम् उदधिं मथनतां मन्दराचलं तद्रेकमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरं द्वादशमं त्रयोदशममेव च अपाययत सुरान् अन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितं ददारकरजैर्वक्षस्येरगां कटकृद्यथा पञ्चदशं वामनकं कृत्वा गादध्वरं बलेः पदत्रयं याचमानः प्रत्यादितसुः त्रिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्त कृत्वा कुपितः निक्षत्राम् अकरोन्महीं ततः सप्तदशे जातः सत्यपत्न्यां पराशरात् चक्रे वेदतरोः शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिते विष्णुषु प्राप्य जन्मनि रामकृष्णौ इति भुवः भगवान् अहरद्भरं ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यति अथासौ युगसन्ध्यायां दस्युप्रायेषु राजसु जनिता विष्णुयशसः नाम्ना कल्किर्जगत्पतिः अवतारा ह्यसङ्ख्येय हरे सत्त्वनिधेर्द्विजाः यदा यथाविधासिनः कुल्याः सरसस्युः सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महोजसः कलाः सर्वे हरेरेव सप्रजापतयस्तथा एते चांसकलाः पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे तन्मगुह्यं भगवतः ययेतत् प्रयतो नरः सायं प्रातर्गृणन् भक्त्या दुःखग्रामाद् विमुच्यते एतद् रूपं भगवतः ह्यरूपस्य चिदात्मनः मायागुणैः विरचितं महदादिभिरात्मनि यथा नभसि मेघौघः रेणुर्वा पार्थिवो निले एवं द्रष्टरिदृश्यत्वम् आरोपितम् अबुद्धिभिः अतः परं यद् वक्तव्यम् अव्यूढगुणव्यूहितम् अदृष्टाश्रितवस्तुत्वात् सजीवो यत्पुनर्भवः यत्रे मे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्ययात्मनि कृते इति तत् ब्रह्मदर्शनं यद्येषोपरता देवी माया वैशारदी मतिः सम्पन्न एवेति विदुर्महिम्नि स्वे महीयते एवं जन्मानि कर्माणि ह्यकर्तुः अजनस्य च वर्णयन्ति स्म कवयः वेदगुह्यानि हृत्पतेः
स वा इदं विश्वममोघलीलः सृजत्यपत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षाड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चित् निपुणेन धातुः अवैति जन्तुः कुमनीष ऊतीः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्यामिवाग्यः स वेदधातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्गपाणेः यो मायया संततयानुवृत्त्या भजेत तत्पादसरोजगन्धं यत् अथेह धन्या भगवन्त इत्थं यद्वासुदेवे अखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्त उग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यं स्वस्त्ययनं महत् तदिदं ग्राहयामास सुतम् आत्मवताम्बरं सर्ववेदेतिहासानां सारं सारं समुद्धृतं स तु संश्रावयामास महाराजं परीक्षितं प्रायोपविष्टं गङ्गायां परीतं परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशाम् एष पुराणार्को धुनोदितः तत्र कीर्तयतो विप्रर्षेः भूरि तेजसः अहं चाध्यगमं तत्र निविष्टः तदनुग्रहात् सोऽहं वः श्रावयिष्यामि यथाधीतं यथामति। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।